ஸ்ரீமதே ராமானுஜாய நமக. ஸ்ரீமதே நிகமாந்த மகாதேசிகாய நமக. This is one of the 28 Desikar Stotrams written by Sri Nigamanta Mahadesikan. Kamasikashtakam. Velukai is a shrine of Sri Nrisimha in Kanchipuram on the southern bank of Vegavati river. Velukai, actually Vel Irukkai. Vel means by his own desire God took his abode here. Irukkai means he is abiding here. So this Kamasika corresponding to Vel Irukkai, which has been corrupted to Velukai now. Kamasikashtakam slokam. Shriman Venkatanathāryah Kavitarkikakeshari Vedantacharyavaryo me Sannidattam Sadahruti. Kamasikashtakam. Shrutinam bhagam vekavadya sadakshinam kamadati vasanjiyat kaschidadbhutakeshari. Shrutinam bhagam vekavadya sadakshinam kamadati vasanjiyat kaschidadbhutakeshari. Tapanendvagninayanaha tapanapachinotu naha तापनीयरहस्यानां सारः कामासिका हरिः. आकण्ठम् आदिपुरुषं कण्ठीरवमुपरि कुण्ठितारादिं वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठबहुमतिमुपासे. बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयं विषमविलोचनमीडे वेगवती पुलिनकेलिनरसिंहं. स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः. पर्यङ्गस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः. प्रायेण प्रणिपेदुष प्रभुरसौ योगं निजं शिक्षयन्. कामानातनुतादशेषजगतां कामासिका केसरी. विकस्वरणकस्वरोक्षतहिरण्यवक्षस्थली निरर्गलविनिर्गलद्रुधिरसिन्धुसन्ध्यायिताः. अवन्तु मदनासिकामनुजपञ्चवक्त्रस्य माम्. अहं प्रथमिकामितः प्रकटिता हवाबाहवः. सटापटलभीषणे सरबसाट्टहासोद्भटे स्फुरत्कृति परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते. कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते. त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च अरक्षति रक्षकैः किमन्यैः इति निश्चितधीः श्रयामि नित्यं. रुहरे वेगवती तटाश्रयं त्वां. त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च अरक्षति रक्षकैः किमन्यैः इति निश्चितधीः श्रयामि नित्यं. नृहरे वेगवती तटाश्रयं त्वाम्. इत्थं स्तुतः सकृतिहाष्टपिरेषपद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः. दुर्दान्तघोरदुरितद्विरदेन्द्रवेदी कामासिका नरहरिर्वितनोतु कामान्. इत्थं स्तुतः सकृतिहाष्टभिरेषपद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः. दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान्. कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः. कामासिकाष्टकं सम्पूर्णं. श्रीमते निगमान्तमहादेशिकाय नमः.